अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमंत्री नरेंद्र मोदी अयोध्यायां श्रीराम जन्मभूमि मंदिरे धर्मध्वजारोहणं विहितवान्। असौ कथितवान् ऐतिहासिकेन कार्यक्रमेण अनेन आबहोः कालात् मनस्सु विद्यमाना पीडा शान्ता। कुरुक्षेत्रे प्रधानमंत्री मोदी श्री गुरु तेग बहादुर वर्यस्य सार्धत्रिशततमे हौतात्म्य दिवसे श्रद्धांजलिं समर्पितवान्। तदीयं धर्माचरणं सिद्धान्तपालनं च विवृतवान् असौ। सहैव भगवतः श्रीकृष्णस्य पवित्रशङ्खस्य पाञ्चजन्यस्य प्रतिकृतेः लोकार्पणमपि प्रधानमन्त्रिणा विहितम्। संविधान दिवसावसरे अद्य देशे विभिन्न कार्यक्रमाः आयोज्यमानाः। संसद भवने संकल्पिते समारोहे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री, लोकसभाध्यक्षः च भवेयुः सम्मिलिताः। मानांकन समवायेन इंडिया रेटिंग्स इत्येतेन प्रवर्तमानार्थं वित्तवर्षार्थं भारतस्य आर्थिकवृद्धिमितेः अनुमानम् अभिवर्ध्य प्रतिशतं 7 कृतम्। मुख्यः आर्थिकपरामर्शदाता वी नागेश्वरन् इत्यसौ उक्तवान् प्रवर्तमाने वित्तवर्षे $4 ट्रिलियन मितम् आंकिकीयरेखनम् अतिक्रान्तुं शक्नुयात् अर्थव्यवस्था। SIR इति गहन पुनरीक्षणक्रमे पश्चिमबंगालराज्ये विवादः तीव्रीभूतः। ममता बनर्जी इत्यसौ केन्द्रमालक्ष्य उन्मुक्तं समाह्वानं कृतवती। भाजपादलीयः नेता शुवेन्दुः अधिकारी निर्वाचनायोगं प्रति लिखितवान् पत्रम्। शीर्षन्यायालये एतस्मिन् प्रकरणे अद्य भवेत् वादश्रवणम्। वैदिक मंत्रोच्चारमये वातावरणे ह्यः प्रधानमंत्री नरेंद्र मोदी श्रीराम मंदिरस्य शिखरे केसरवर्णस्य धर्मध्वजाम् उत्तोलितवान्। ध्वजस्थापनपरः एषः कार्यक्रमः विवाहपञ्चम्याम् अभिजित् मुहूर्ते सम्पन्नम्। धर्मत्यागसाहसादीनां प्रतीकभूते एतस्मिन् केसरवर्णयुते ध्वजे 3 मुख्यानि प्रतीकचिह्नानि सन्ति। ध्वजे तावत् ओम् इत्येतस्य, सूर्यस्य अथ कोविदारवृक्षस्य च अङ्कनं विहितमस्ति। प्रधानमन्त्री तत्र कार्यक्रमे उक्तवान् एषः पवित्रः केसरवर्णयुतः ध्वजः भारतीय सभ्यतायाः पुनर्जागरणस्य प्रतीकभूतः अस्ति इति। ये धर्म ध्वजा केवल एक ध्वजा नहीं, ये भारतीय सभ्यता के पुनर्जागरण का ध्वज है। इसका भगवा रंग, इस पर रचित सूर्यवंश की ख्याति, वर्णित ओम शब्द और अंकित कोविदार वृक्ष राम राज्य की कीर्ति को प्रतिरूपित करता है। ये ध्वज संकल्प है, ये ध्वज सफलता है, ये ध्वज संघर्ष से सृजन की गाथा है, ये ध्वज सदियों से चले आ रहे स्वप्नों का साकार स्वरूप है। ये ध्वज संतों की साधना और समाज की सहभागिता की सार्थक परिणति है। साथियों, आने वाली सदियों और सहस्र शताब्दियों तक ये धर्म ध्वज प्रभु राम के आदर्शों और सिद्धांतों का उद्घोष करेगा। ततः पूर्वं प्रधानमंत्री नरेंद्र मोदी श्री अन्नपूर्णा मंदिरे रामदरबार इत्यस्य गर्भगृहे अथ श्रीरामस्य बालस्वरूपस्य गर्भगृहे विध्यनुसारं पूजाम् अर्चनां च विहितवान्।
प्रधानमंत्री नरेंद्र मोदी तत्रैव उक्तवान् यत् अयोध्यानगर्याः विकासस्य नूतनगाथा लिख्यमाना अस्ति। असौ कथितवान् यत् अयोध्यानगरी अद्यत्वे विकासाध्यात्मयोः सङ्गमस्य प्रारूपभूता अस्ति। भगवतः श्रीरामस्य बालस्वरूपयुतस्य विग्रहस्य प्राणप्रतिष्ठायाः समनन्तरम् अत्र 45 कोट्यधिकाः श्रद्धालवः दर्शनार्थम् आगतवन्तः इति। प्रधानमंत्री नरेंद्र मोदी अयोध्यायां सरयूतटस्थिते सप्तमन्दिरे अपि पूजानुष्ठानं विहितवान्। भगवतः श्रीरामस्य जीवनयात्राक्रमे सहकृतानां समाजस्य प्रत्येकं वर्गेण सम्बद्धानां जनानां सम्मानने निर्मितानि एतानि सप्तमन्दिराणि सन्ति। वस्तुतः सप्तमण्डलानां समूहः एषः अस्ति। मन्दिरमण्डपेषु महर्षि वाल्मीकेः, महर्षि वसिष्ठस्य, महर्षि विश्वामित्रस्य, अगस्त्य ऋषेः, निषादराजस्य, शबरी मातुः, ऋषिपत्न्याः अहल्यायाः च प्रतिमाः प्रतिष्ठिताः सन्ति। सप्तमण्डपानां निर्माणं श्रीराममन्दिरपरिसरस्य अङ्गत्वेन एव कृतमस्ति। अनेन हि भक्तवत्सलस्य श्रीरामस्य समाजेन सह सम्बन्धः द्योतितः भवति। भगवता श्रीरामेण गुरुवसिष्ठद्वारा ज्ञानमर्जितं, निषादराजेण प्रेम, अथ च शबरीमात्रा मातृत्वभावः प्राप्तः इति। कि राम मंदिर का दिव्य प्रांगण भारत के सामूहिक सामर्थ्य की भी चेतना स्थली बन रहा है। यहां सप्त मंदिर बने हैं। यहां माता शबरी का मंदिर बना है, जो जनजातीय समाज के प्रेम भाव और आतिथ्य परंपरा की प्रतिमूर्ति है। यहां निषादराज का मंदिर बना है। ये उस मित्रता का साक्षी है जो साधन नहीं, साध्य को, उसकी भावना को पूजती है। यहां एक ही स्थान पर माता अहिल्या है, महर्षि वाल्मीकि है, महर्षि वशिष्ठ है, महर्षि विश्वामित्र है, महर्षि अगस्त्य है और संत तुलसीदास है। रामलला के साथ साथ इन सभी ऋषियों के दर्शन भी यहीं पर होते हैं। ये मंदिर हमारी आस्था के साथ साथ मित्रता, कर्तव्य और सामाजिक सद्भाव के मूल्यों को भी शक्ति देते हैं। भगवतः श्रीरामस्य नगर्याम् अयोध्यायां श्रीराममन्दिरस्य शिखरे ऐतिहासिकं धर्मध्वजोत्तोलनं सम्पन्नम्। एतस्मिन् हि कार्यक्रमे प्रसारभारत्याः अध्यक्षः डॉक्टर नवनीत सहगलः अपि सम्मिलितः अभवत्। असौ हि कार्यक्रमम् एतम् ऐतिहासिकं प्रतिपादितवान्। बहुत अच्छा में लग रहा है। मैं यहाँ जिलाधिकारी रहा हूँ, तो हमने रामलला को जब टेंट में देखते थे तो ये होता था कि एक मंदिर कब बनेगा। मंदिर बना है, आज ध्वजारोहण भी हो गया, मंदिर की सभी व्यवस्थाएं पूर्ण हुई। सनातन के लिए एक बहुत बड़ा दिन है और हर एक भारतवासी के लिए ये एक संतोष का दिन है। अयोध्या कार्यक्रमस्य अनन्तरं प्रधानमंत्री नरेंद्र मोदी हरियाणा राज्यस्य प्रवासावधौ कुरुक्षेत्रे भगवतः श्रीकृष्णस्य पवित्रशङ्खस्य पाञ्चजन्यस्य सम्मानने नवनिर्मितस्य प्रतिकृतेः लोकार्पणं कृतवान्। प्रधानमंत्री तत्र महाभारतानुभवकेन्द्रस्य अपि अवलोकनं कृतवान्। एतत् हि गहनम् अनुभवात्मककेन्द्रमस्ति, यत्र महाभारतस्य महत्त्वपूर्णप्रसङ्गाः प्रदर्शिताः सन्ति। वस्तुतः अनेन केन्द्रेण महाभारतस्य सांस्कृतिकम्, आध्यात्मिकं च महत्त्वं निदर्शितं भवति इति। प्रधानमंत्री कुरुक्षेत्रे एव श्री गुरु तेग बहादुर वर्यस्य हौतात्म्य दिवसोपलक्ष्ये आयोजिते कार्यक्रमे सहभागितां कृतवान्। सिख धर्मस्य नवम गुरोः श्री गुरु तेग बहादुर वर्यस्य सार्धत्रिशततमे हौतात्म्य दिवसोपलक्ष्ये एषः कार्यक्रमः आयोजितः आसीत्। प्रधानमंत्री तत्र श्री गुरु तेग बहादुर वर्यं प्रति श्रद्धाञ्जलिम् अर्पितवान्। असौ च कथितवान् यत् तदीयं धर्माचरणं सिद्धान्तानुपालनं च अद्वितीयमासीत्। प्रधानमंत्री एतस्मिन् अवसरे कॉफी टेबल बुक इति पुस्तकविशेषस्य, स्मारकभूतायाः प्रैषचिटिकायाः, नाणकविशेषस्य च लोकार्पणं कृतवान्।
प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यप्रणालिकया हैदराबादस्य राजीव गान्ध्यान्ताराष्ट्रिये विमानपत्तने सफ्रान एयरक्राफ्ट इंजन सर्विसेज इंडिया इत्याख्यस्य सुविधाकेन्द्रस्य उद्घाटनं कुर्यात्। प्रथमं तावत् प्रायः 1300 कोटि मूल्यव्ययेन विकसिते एतस्मिन् अत्याधुनिके सुविधाकेन्द्रे विश्वस्तरीयसेवासम्बद्धानि उपकरणानि उपलब्धानि भविष्यन्ति इति। अद्य देशः स्वीयं 67तमं संविधानदिवसं परिपालयति। ऐषमः संविधानदिवससमारोहस्य विषयः अस्ति अस्माकं संविधानम् अस्माकं स्वाभिमानम् इति। एतस्मिन् हि अवसरे सकले अपि देशे अनेके कार्यक्रमाः आयोजिताः भवेयुः। नवदिल्लीस्थिते संविधानसदनस्य केन्द्रीयकक्षे आयोज्यमाने मुख्यसमारोहे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः, प्रधानमंत्री नरेंद्र मोदी, लोकसभायाः अध्यक्षः ओम बिड़ला च अथ केन्द्रीयमन्त्रिणः समेत्य अनेके सांसदाः तत्र सम्मिलिताः भवेयुः। संविधानदिवसस्य अवसरे देशे कोटिशः जनाः भारतीयसंविधानस्य प्रस्तावनायाः पाठं कुर्युः। राष्ट्रपतिवर्या एतस्य प्रस्तावनापाठस्य नेतृत्वं कुर्यात्। कार्यक्रमस्य अवसरे संविधानस्य अनूदितं संस्करणं 9 भाषासु प्रकाशितं स्यात्। एतेन सह विशेषस्मारकपुस्तकस्य भारत के संविधान से कला और कैलीग्राफी इत्येतस्य अपि विमोचनं समाचरितं भवेत्। अवधेयं यत् देशे प्रतिवर्षं नवंबर मासस्य 26तमे दिनाङ्के संविधानदिवसः परिपाल्यते। यतोहि गतशताब्द्याः 49तमे वर्षे नवेम्बर मासस्य 26 दिनाङ्के 18 11 मासानि अथ 2 वर्षाणि यावत् सततं कृतेन महता श्रमेण सज्जितं संविधानं संविधानसभा द्वारा अभिस्वीकृतं गतमासीत् इति। रेटिंग एजेंसी इंडिया इत्येतेन मानांकन प्रदानाभिकरणेन ऐषमः वित्तवर्षाय भारतस्य आर्थिकवृद्धिमितेः अनुमानं प्रकटितमस्ति। एतदनुसारं भारतस्य आर्थिकवृद्धिमितिः समेध्य 7% भविष्यति। तत्रैव मुख्य आर्थिक परामर्शदाता वी नागेश्वरन् इत्यसौ उक्तवान् यत् प्रवर्तमाने वित्तवर्षे अर्थव्यवस्था हि तावत् $4 ट्रिलियन मितात् अधिका भवितुम् अर्हति इति। SIR इति विशिष्टे गहन पुनरीक्षणक्रमे पश्चिमबंगालराज्ये विवादः तीव्रीभूतः अस्ति। एतस्मिन् हि प्रकरणे ममता बनर्जी इत्यसौ केन्द्रम् आलक्ष्य उन्मुक्ततया समाह्वानं प्रकाशितवती। तत्रैव भाजपादलीयः नेता सुवेन्दुः अधिकारी इत्यसौ निर्वाचनायोगं प्रति पत्रं विलिखितवान्। अद्य तावत् एतस्मिन् प्रकरणे शीर्षन्यायालये वादश्रवणं समाचरितं भवेत्। आगामि वर्षे आयोक्ष्यमाणे ICC T20 वर्ल्ड कप इत्येतां प्रतियोगितामालक्ष्य नियमः प्रकाशितं गतः। अवधेयं यत् प्रतियोगितायाः अन्तर्गतं प्रथमा क्रीडा फेब्रुवरी मासस्य 7मे दिनाङ्के आयोक्ष्यते। एतस्मिन् हि क्रमे भारते आहत्य 5 स्थानेषु अथ श्रीलङ्कादेशे 3 स्थानेषु एषा वैश्विकी प्रतियोगिता समायोजयिष्यते इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।